స్టార్ట్ స్టార్ట్ చే అమ్మగా నా పేరు ధ్రువ్. మా అమ్మగారు పేరు సౌజన్య దేవి. మా నాన్నగారు పేరు శ్రీనివాస్ కుమార్. ఇంకా మా భగవద్గీత టీచర్ పేరు సుధా మ్యామ్. ఇప్పుడు నేను 13th చాప్టర్ చెప్తున్నాను. ఓం శ్రీకృష్ణాయ పరమాత్మనే నమః. శ్రీమద్భగవద్గీత అథ త్రయోదశోऽధ్యాయः. क्षेत्रक्षेत्रज्ञविभागयोगः. श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमिच्च विधीयते. क्षेत्र एतज्जो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्वितः. क्षेत्रज्ञं चापि मां विद्धि सर्वक्षेत्रेषु भारत. क्षेत्रक्षेत्रज्ञयोः ज्ञानं तज्ज्ञानं मतं मम. तत्क्षेत्रं यच्च यादृक् च तद्विकार्य तस्य यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु. ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक्. ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः. मा भूतानि अहङ्कारः बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकं च पञ्चचेन्द्रियगोचराः. ఇచ్ఛాద్వేష इच्छा द्वेषः सुखं दुःखं सङ्घातश्चेतना धृतिः. एतत् क्षेत्रं समासेन सविकारमुदाहृतम्. अमानित्वमदङ्गित्वम् अहिंसाक्षान्तिराजवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः. तत्क्षेत्रं यच्च यादृक् च ఇంద్రియార్థేష్ इन्द्रियादेषु वैराग्यम् अनहङ्कार एव च जन्ममृत्युजराव्याधि दुःखदोषनिदर्शनम् असक्तिरनविश्रङ्गः दुःखदारगृहादिषु नित्यं च सनचित्तत्वम् अष्टानिष्टोपपत्तिषु. మై मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अर्तेषु संसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम्. एतत् ज्ञानमिति प्रोक्तम् अज्ञानं यत् यदा ज्ञेयं यत् तत् प्रवक्ष्यामि. यदि ज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न शक्तनासदुच्यते. ज्ञेयं यत् सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमानुच्य तिष्ठति. सर्वतः सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च. బహి బహిరంతస్ वैरन्तश्च भूतानां भोक्तृत्वे अचरं चरमेव च. सूक्ष्मत्वात् तद्विज्ञेयं दूरस्थं चान्तिके च तत्. అవిభక్తం अविभक्तं च भूतेषु विभक्तमेव च स्थितं. भूतभर्तृ च तज्ज्ञेयं ग्रसिष्ठु प्रभविष्णु च. ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते. ज्ञानं ज्ञेयं ज्ञानगम्यं सर्वस्य निष्ठितम्. इति क्षेत्रं तदा ज्ञानं ज्ञेयं चोक्तं समासतः. मद्भक्तये तद्विज्ञाय मद्भावायोपपद्यते. यदा सर्वगतं सौक्ष्म्यात् ప్రకృతిం प्रकृतिं पुरुषं चैव विज्ञानादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान्. कार्यकरणकर्तृत्वे हेतुप्रकृतिरुच्यते. पुरुषः सुखदुःखानां भोक्तृत्वे हेतुरुच्यते. पुरुषः प्रकृतिस्थो हि ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोष्य सहस्रजन्मसु. उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तः देहेऽस्मिन् पुरुषः परः. य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽपि जायते.
हम्म यथा ध्याने ध्यानेन आत्मा पश्यन्ति केचिदात्मनमात्मना अन्ये साङ्ख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वा नेभ्यः उपासते तेऽपि चातितरञ्चैव मृत्युं श्रुतिपरायणाः हम्म यावत् या समजायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञ संयोगात् तद्विद्धि भरतर्षभ समं हम्म सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् हम्म विनश्यत्स्व विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् सर्वत्र समाश्रितमीश्वरं नैनस्यात्मनात्मानं ततो याति परां गतिम् हम्म सर्वतः प्रकृत्यैव च प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः यः पश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूत हम्म यदा भूतपृथग्भावम् एकस्तमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा हम्म अनादित्वं निर्गुणत्वात् परमात्मायमव्ययः हम्म शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते हम्म यथा यदा सर्वगतं सौक्ष्म्यात् आकाशं न आकाशं नोपलिप्यते सर्वत्रावस्थितो देहे असौ भूय तथात्मनोपलिप्यते हम्म यथा यदा प्रकाशप्रच्छेकः कृत्स्नं लोकं विमं रविः क्षेत्रक्षेत्रं क्षेत्रं क्षेत्री क्षेत्रक्षेत्रं तथा तथा कृत्स्नं कृत्स्नम् प्रकाशयति भारत हम्म क्षेत्र लास्ट क्षेत्र क्षेत्रज्ञ योरेवम् क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरङ्गेन चक्षुषा हम्म भूतप्रकृतिमोक्षं च ये विदुर्यन्ति ते परम् हम्म అయిపోయింది ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णाय संवादे కృష్ణార్జున श्रीकृष्णार्जुनसंवादे क्षेत्रक्षेत्रज्ञविभागयोगो नाम त्रयोदशोऽध्यायः మధ్యలో మధ్యలో ఆగిపోతూ ఉంది ధ్రువ్ ఏ శ్లోకం అడిగితే ఆ నంబర్తో అడిగితే చెప్తావా ఫిఫ్త్ శ్లోకం చెప్పు मयि चानन्ययोगेन भक्तिरव्यभिचारिणी ఫైవ్ विविक्तदेशसे ఫైవ్ నాన్న ఫైవ్ मा भूत ఎస్ अन्यहङ्कारः तिरव्यक्तमेव च इन्द्रियाणीतसैकं च पञ्चचेन्द्रियगोचराः 11 చెప్పు अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यततोऽन्यथा 17 చెప్పు ज्योतिषामपि तज्ज्योतिः तमसः परमुच्यते ఉమ్, జ్ఞానం ज्ञानं ज्ञेयं ज्ञानगम्यं सर्वस्य निष्ठितम् 23 చెప్పు 23 య ఏవం य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि स भूयोऽपि जायते 30 చెప్పు యదా यदा सर्वगतं सौक्ष्म्यात् 30 यदा प्रकाशयत् గుర్తెచ్చుకో 30 यदा प्रकाशयत्येकः యదా భూత పృథగ్భావం
यदा भूतपृथक्भावम् एकस्थमनु पश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा 34 చెప్పు లాస్ట్. क्षेत्रं क्षेत्रज्ञयोरेव अन्तरज्ञानचक्षुषा भू- भूतप्रकृतिमोक्षं च ये विदुर्यान्ति ते परम् ఎస్ నాన్న, బాగా చెప్పావు. కాకపోతే ఏంటంటే మధ్యలో కొంచెం ఆగి ఆగే వచ్చినాయి కాబట్టి లైన్ కొంచెం మిస్ అయింది, కానీ బాగుంది, చాలా బాగుంది. గుడ్ నాన్న, బాగా ఏ శ్లోకం అడిగితే అది చెప్పావు. వెరీ గుడ్. నెక్స్ట్ చాప్టర్ కూడా ఇలాగే నేర్చుకో. ఓకే. ఓకే